इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। महाकुम्भः एकतायाः महायज्ञः इति प्रवदन् महाकुम्भं प्राशंसत् प्रधानमन्त्री अभिव्यक्तवान् च यत् भारतं स्वरिक्थेषु वर्तते गौरवान्वितम्। वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया निगदितं यत् वैश्विकव्यवस्था विकसितदेशैः नैव निर्धारयिष्यते। व्यापारे प्रौद्योगिक्यां च नूतन विश्वव्यवस्थायां महत्वपूर्णां भूमिकां निभालयिष्यति भारतम्। संयुक्त राष्ट्र मानवाधिकार परिषदि भारतेन पाकिस्तानं भृशं कट्वालोचितं। प्रोक्तं च यत् पाकिस्तानं अन्ताराष्ट्रिय सहयोगे निर्भरः एकः असफलः देशो विद्यते। अपि च पश्चिमीय विक्षोभस्य सक्रियतया हिमाचलप्रदेशे अतिवृष्टिः हिमपातः च जायते। ऋतुविभागेनाद्य उत्तराखण्डस्य विविधेषु भागेषु अत्यधिक हिमवृष्ट्याः कारणेन सुरक्षादृशा पीतसञ्चेतना प्रख्यापिता। अथ वार्ताः विस्तरेण। महाकुम्भः एकतायाः महायज्ञः इति प्रवदन् महाकुम्भस्य प्रशंसां कुर्वन् च प्रधानमन्त्री नरेन्द्र मोदी अद्य अभिव्यक्तवान् यत् भारतं स्वस्य न्यासस्योपरि गर्वं करोति, नूतनया ऊर्जया सह अग्रे गच्छदस्ति इति। प्रधानमन्त्री अवदत् यत् महाकुम्भस्य सफलता आधुनिक प्रबन्धन व्यावसायिकानां नियोजनस्य नीतिविशेषज्ञानां च कृते अध्ययनस्य विषयो विद्यते। असौ दृढतया उक्तवान् यत् संसारे कस्मिन्नपि देशे एतादृशस्य समानान्तरस्य उद्धरणं नास्ति, तथा च 44,000 वर्षाणाम् अनन्तरं सन्ताः पुनः विकसित भारतस्य कृते नूतनं सन्देशम् अददुः। श्रीमोदी अद्य सामाजिकान्तर्जालीयालेखे एतान् विचारान् अलिखत्। प्रयागराजनगरे तिसृणां नदीनां संगमतटे कोटिशः जनाः कथं समागच्छन् इति सकलं हि विश्वम् आश्चर्येण अपश्यत् इत्यपि श्रीमोदी कथितवान्। रेलमन्त्री अश्विनी वैष्णवः अद्य विज्ञापितवान् यत् प्रयागराजे महाकुम्भाय 16,000 रेलयानानि सञ्चालितानि। प्रयागराज रेलस्थानके वार्ताहरैः समं संलापे श्रीवैष्णवः अवोचत् यत् प्रयागराजतः भूयोऽपि 50,00,000 जनाः रेलयानैः गमनागमनस्य स्वयात्रां सम्पूरितवन्तः। श्रीवैष्णवः सूचितवान् यत् रेलविभागेन विगत 2.5 वर्षतः अस्मै कार्याय स्वक्षमता प्रदर्शिता। अपि च प्रायशः 5,000 कोटिरूप्यकाणां निवेशः अपि जातः। असौ प्रख्यापितवान् यत् महाकुम्भाय अनुष्ठानाय 21 आन्तरभौममार्गाः उपरिमार्गाः च निर्मिताः। श्रीवैष्णवः प्रोक्तवान् यत् यात्रिणां सुगमयात्रायै एषा योजना लक्ष्यकेन्द्रिता आसीत्। बहुत ही क्लोज कोऑर्डिनेशन रहा राज्य की पुलिस के साथ, आरपीएफ का, जीआरपी का और जो रैपिड एक्शन फोर्स वगैरह जो लगी सबका क्लोज कोऑर्डिनेशन रहा। रेलवे के सभी विभागों का बहुत अच्छा क्लोज कोऑर्डिनेशन रहा। इस पूरे महाआयोजन 45 दिनों में सब जगह श्रद्धालुओं को प्रधानमंत्री श्री नरेंद्र मोदी जी ने हमेशा हमको ये मार्गदर्शन दिया कि इसको आप क्राउड की तरह न समझें, श्रद्धालुओं की श्रद्धा को समझें। वित्तमन्त्री निर्मला सीतारामन् इत्येषा अवदत् यत् वैश्विकरूपेण सर्वासां समस्यानां विरुद्धं भारतं तीव्रवृद्ध्या अग्रे गच्छत् इति। अद्य नवदिल्ल्यां वार्ताहरसम्मेलनं अभिसम्बोधयन्ती वित्तमन्त्री अवोचत् यत् वैश्विकापूर्ति श्रृंखला केन्द्रीकृत संकटान् जनयति। अनया अग्रे समुदीरितं यत् अयं समयः रुचिकरः विद्यते, तावत् समाह्वानकरोऽपि विद्यते। मन्त्रिणा निगदितं यत् वैश्विकव्यवस्था विकसितदेशैः नैव निर्धारयिष्यते। व्यापारः प्रौद्योगिकी च नूतनायां वैश्विकव्यवस्थायां महत्वपूर्णभूमिकां निभालयिष्यतः। भारताय च भागग्रहणं महनीयं भविष्यति। श्रीमती सीतारामनः अवदत् यत् विकसितदेशेभ्यः अपि प्रौद्योगिक्याः प्रतिभायाः च आवश्यकता वर्तते इति।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। दिल्ली विधानसभायाम् अद्य पुनः चर्चा समारब्धा, यस्यां चर्चायां विगत आपदलस्य सर्वकारस्य आसवनीतिविषये सीएजी इत्येतस्य विवरणविषये परिचर्चा जाता। चर्चायाः प्रारम्भं कुर्वन् मालवीयनगरस्य विधायकः सतीश उपाध्यायः प्रावोचत् यत् सीएजी विवरणेन अभिज्ञायते यत् 21-2000 वर्षे क्रियान्वितेन आसवनीतिकारणेन सर्वकारीयकोषस्य 200 कोट्यधिकस्य राजस्वस्य हानिः अजायत। अन्यया विधानसभा सदस्यया शिखा रॉय इत्यनया याच्या कृता यत् विवरणमनुसृत्य अन्वीक्षणं नूनमेव भवतु, सहैव दोषिणो निरुध्य कार्यान्वयनमपि अनया अभियाचितमस्ति। ध्येयमस्ति यत् दिवसद्वयपूर्वं मुख्यमन्त्रिणा रेखा गुप्ता इत्यनया सीएजी विवरणस्य प्रस्तवनपूर्वकम् अस्य काण्डस्य उद्घाटनं कृतमासीत्। अतः पूर्वम् आम आदमी पार्टीति दलस्य विधायकैः अद्य विधानसभायाः बहिस्तात् विरोधप्रदर्शनं समाचरितम्। एतैः आरोपाः आरोपिताः यदि विधानसभायां प्रवेष्टुं नैव अनुमताः एषः पदक्षेपः अलोकतान्त्रिकः अस्ति इत्युक्त्वा विपक्षनेत्री आतिशी सञ्चारमाध्यमानि प्रत्यपादयत् यत् आरक्षि अधिकारिणो निगदन्तो वर्तन्ते यत् आपविधायकाः निलम्बायिताः सन्ति, अतः ते विधानसभां प्रवेष्टुं न अर्हन्ति। केन्द्रीय वाणिज्योद्योग मन्त्री पीयूषगोयलः अद्य मुम्बय्यां भारत कॉलिंग इत्याख्यस्य सम्मेलनस्य उद्घाटनं कृतवान्। सम्मेलनं सम्बोधयता पीयूषगोयलेन प्रतिपादितं यत् मेक इन इण्डिया, डिजिटल इण्डिया, स्टार्टअप इण्डिया, आत्मनिर्भर भारत इत्येतान् उपक्रमान् समेत्य प्रशासनस्य कार्यनीतिकपदक्षेपः अद्भुतस्तरे नवाचारस्य आधारभूतावसंरचनायाश्च विकासम् आर्थिक परिवर्तनं च समेधयति। अनेनोक्तं यत् देशे बृहदवसराः सृज्यन्ते, अपि च कौशलनिर्माणम् अर्थव्यवस्थां प्रबलं करोतीति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, या हि चतुर्दिवसीय यात्रान्तर्गतम् अद्य गुजरात प्रदेशं सम्प्राप्तवती, तत्र असौ अद्य प्रतिष्ठितैकता प्रतिमायाः भ्रमणं कृत्वा लौहपुरुषाय सरदार वल्लभभाई पटेलवर्याय पुष्पाञ्जलिं समर्पितवती। अनया एकतानगरे नैकेषां प्रमुखाणाम् आकर्षणानामपि अवलोकनं कृतवती। स्वयात्रायाः द्वितीये दिने राष्ट्रपतिः अद्य अहमदाबादनगरे राष्ट्रिय डिजाइन इत्येतस्य संस्थानस्य 44तमे दीक्षान्तसमारोहे सम्मिलिता भविष्यति। पश्चिमीय विक्षोभस्य सक्रियतया हिमाचलप्रदेशे अतिवृष्टिः हिमपातः च जायमानो वर्तते। हिमाचलप्रदेशस्य उपरि क्षेत्रेषु अतिहिमपातेन वृष्ट्या च नारंगवार्णिकी सञ्चेतना प्रसारिता। ऋतुविभागेन अद्य उत्तराखण्डस्य विविधेषु भागेषु अत्यधिकवृष्ट्याः तुषारवृष्ट्याश्च कारणेन सुरक्षादृशा पीतवार्णिकी जनसञ्चेतना प्रख्यापिता। एतदतिरिच्य श्वः उत्तरकाशी, चमोली, रुद्रप्रयाग, टिहरी गढ़वाल, पिथौरागढ़, बागेश्वर क्षेत्राणां पर्वतीयस्थानकेषु अत्यधिकं हिमपातस्य अनुमानं समाश्रित्य नारंग सञ्चेतना विज्ञापिता। जनैः आग्रहः कृतः यत् ते प्रतिकूल ऋतौ अवधानेन सतर्कतया च निवसेयुः। यूरोपीय आयोगस्य अध्यक्षा उर्सुला वॉन डेर लेयन वर्या अद्य दिल्लीं सम्प्राप्ता वर्तते। दिल्ल्यां तदीय स्वागत सपर्या स्वास्थ्य परिवार कल्याण राज्यमन्त्रिणा अनुप्रिया पटेल वर्यया विमानपत्तनं गत्यैव समाचरिता। एषा अद्य विदेशमन्त्रिणं डॉ एस जयशंकरं मेलितवती। अत्रान्तरे विदेशमन्त्रिणा सन्दृष्टं यत् सः यूरोपीय संघेन सह पुनः सुदृढ सम्बन्ध स्थापनायाः तदीयं यत्नं श्लाघते। इति वार्ताः।